करालवदनां घोरां मुक्तकेशीं मृगजां कालिकां दक्षिणां दिव्यां मुण्डमाला विभूषितां सद्यश्चिन्नशिरःखड्गमामाधोर्ध्वकराम्बुजाम् अभयं वरदं चैव दक्षिणाधोर्ध्वपाणिकां महामेघप्रभां श्यामां तथा चैव दिगम्बरीं कण्ठावसक्तमुण्डालीगलद्रुधिरचर्चितां कर्णावतं सदानीतशवयुग्मभयानकां घोरदंष्ट्रां करालाश्चां पीनोन्नतपयोधराम् महामेघप्रभां श्यामां तथा चैव दिगम्बरीं कण्ठावसक्तमुण्डालीगलद्रुधिरचर्चितां कर्णावतं सदानीतशवयुग्मभयानकां घोरदंष्ट्रां करालाश्चां पीनोन्नतपयोधराम् रक्तधारा विस्फुरितानां घोरनावान महारौद्रीं स्मशानालयवासिनीं बालार्कमण्डलाकारलोचनश्रुतयान्वितां दन्तुरां दक्षिणव्यापी मुक्तालम्बिकचोष्टयां अवरूपमहादेवहृदयोपरि संस्थितां शिवाभिर्घोरराभाभिः चतुर्दिक्षु समन्वितां महाकालेन च समं विपरीतरतात्मना